ॐ श्रीनरसिंहस्तोत्र। नरसिंहकवचं वक्ष्ये प्रह्लादेनोदितं पुरा। सर्वरक्षाकरं पुण्यं सर्वोपद्रवनाशनं सर्वसम्पत्करं चैव स्वर्गमोक्षप्रदायकं। ध्यात्वा नरसिंहदेवेशं हेमसिंहासनस्थितं विव्रतास्यं त्रिनयनं शरदिन्दुसमप्रभं लक्ष्म्यालिङ्गितवामाङ्गं विभूतिभिरुपाश्रितं चतुर्भुजं कोमलाङ्गं स्वर्णकुण्डलशोभितं सरोजशोभितोरस्कं रत्नकेयूरमुद्रितं तप्तकाञ्चनसङ्काशं पीतनिर्मलवासनम् इन्द्रादिसुरमौलिस्तस्फुरन्माणिक्यदीप्तिभिः विराजितपदं द्वन्द्वं शङ्खचक्रादिभेतिभिः गरुत्मता सविनयं स्तूयमानं मुदान्वितं स्वहृत्कमलसंवासं कृत्वा तु कवचं पठेत्। नरसिंहो मे शिरः पातु लोकरक्षात्मसम्भवः सर्वगोपीस्तवं वास फालं मे रक्षतु ध्वनिं। नरसिंहो मे दशो पातु सोमसूर्याग्निरोचनं स्मृति मे पातु नरहरि मुनिर्वर्यस्तुतिप्रियः। नाशां मे सिंहनाशस्तु मुखं लक्ष्मीमुखप्रियः सर्वविद्याधिपः पातु नरसिंहो रशनां मम। वक्रं पादविन्दुवदनः सदा प्रह्लादवन्दितः नरसिंहः पातु मे कण्ठं स्कन्दो भूभरणात्कृतः दिव्यास्त्रौ शोभितभुजौ नरसिंहः पातु मे भुजौ। करो मे देववरदो नरसिंहः पातु सर्वतः हृदयं योगिसाध्यश्च निवासं पातु मे हरिः। मध्यं पातु हिरण्याक्षः वक्षकुक्षिविदारणः नाभिं मे पातु नरहरिः स्वनाभिब्रह्मसंस्तुतः। ब्रह्माण्डकोट्यकट्यां यस्यासौ पातु मे कटिं गुह्यं मे पातु गुह्यानां मन्त्राणां गुह्यरूपधृक्। उरुमनोभवः पातु जानुनी नररूपधृक् जङ्घे पातु धराभार हर्ता योषौ नृकेसरी। सुरराज्यप्रदः पातु पादौ मे नृहरीश्वरः सहस्रशीर्षा पुरुषः पातु मे सर्वसस्तनुं। महोग्रः पूर्वतः पातु महावीराग्रजोद्गतः महाविष्णुर्दक्षिणे तु महाज्वालस्तु नैऋतौ। पश्चिमे पातु सर्वेषु दिशि मे सर्वतोमुखः। नरसिंहः पातु वायव्यां सौम्यां भूषणविग्रहः ईशान्यां पातु भद्रौ मे सर्वमङ्गलदायकः। संसारभयदः पातु मृत्युर्नृकेसरी। इन्द्रं नरसिंहकवचं प्रह्लादमुखमण्डितं भक्तिमान्यः पठेन्नित्यं सर्वपापै प्रमुच्यते। पुत्रवान् धनवान् लोके दीर्घायुरुपजायते यं यं कामयते कामं तं तं प्रत्यो न संशयम्। सर्वत्र जयमाप्नोति सर्वत्र विजयी भवेत्। भूम्यन्तरिक्षदिव्यानां ग्रहाणां विनिवारणं वृश्चिकोरगसम्भूत विशापहरणं परं ब्रह्मराक्षसयक्षाणां दूरोत्संसारकारणं। भूर्जे वा तालपत्रे वा कवचं लिखितं शुभं करमूले धृतं येन
सिद्धेयुः कर्मसिद्धयः देवासुरमनुष्येषु स्वं स्वमेव जयं लभेत् एकसन्ध्यं त्रिसन्ध्यं वा यः पठेत् नियतो नरः सर्वमङ्गलमाङ्गल्यं भुक्तिमुक्ति च विन्दति 32सहस्राणि पठेच्छुद्धात्मनः नृणां कवचस्यास्य मन्त्रस्य मन्त्रसिद्धि प्रजायते अनेन मन्त्रराजेन कृत्वा भस्माभिमन्त्रणं तिलकं विन्यसेध्यस्तु तस्य ग्रहभयं हरेत् त्रिवारं जपमानस्तु दन्तं वार्यभिमन्त्र च प्रासयेद्यो नरो मन्त्रं नरसिंहध्यायमाचरेत् तस्य रोगा प्रणश्यन्ति ये च शुकुक्षिसम्भवा किमन्त्रबहुनोक्तेन नरसिंहसदृशो भवेत् मनसा चिन्तितं यस्तु स तच्च प्रात्योत संशयम् नरसिंहकवचं वक्ष्ये प्रह्लादेनोदितं पुरा सर्वरक्षाकरं पुण्यं सर्वोपद्रवनाशनं सर्वसम्पत्करं चैव स्वर्गमोक्षप्रदायकं ध्यात्वा नरसिंहदेवेशं हेमसिंहासनस्थितं विव्रतास्यं त्रिनयनं शरदिन्दुसमप्रभं लक्ष्म्यालिङ्गितवामाङ्गं विभूतिभिरुपाश्रितं चतुर्भुजं कोमलाङ्गं स्वर्णकुण्डलशोभितं सरोजशोभितोरस्कं रत्नकेयूरमुद्रितं तप्तकाञ्चनसङ्काशं पीतनिर्मलवासनम् इन्द्रादिसुरमौलिस्तस्फुरन्माणिक्यदीप्तिभिः विराजितपदं द्वन्द्वं शङ्खचक्रादिभेतिभिः गरुत्मता सविनयं स्तूयमानं मुदान्वितं स्वहृत्कमलसंवासं कृत्वा तु कवचं पठेत् नरसिंहो मे शिरः पातु लोकरक्षात्मसम्भवः सर्वगोपीस्तवं वास फालं मे रक्षतु ध्वनिं नरसिंहो मे दशो पातु सोमसूर्याग्निरोचनं स्मृति मे पातु नरहरि मुनिर्वर्यस्तुतिप्रियः नाशां मे सिंहनाशस्तु मुखं लक्ष्मीमुखप्रियः सर्वविद्याधिपः पातु नरसिंहो रशनां मम वक्रं पादविन्दुवदनः सदा प्रह्लादवन्दितः नरसिंहः पातु मे कण्ठं स्कन्दो भूभरणात्कृतः दिव्यास्त्रौ शोभितभुजौ नरसिंहः पातु मे भुजौ करो मे देववरदो नरसिंहः पातु सर्वतः हृदयं योगिसाध्यश्च निवासं पातु मे हरिः मध्यं पातु हिरण्याक्षः वक्षकुक्षिविदारणः नाभिं मे पातु नरहरिः स्वनाभिब्रह्मसंस्तुतः ब्रह्माण्डकोट्यकट्यां यस्यासौ पातु मे कटिं गुह्यं मे पातु गुह्यानां मन्त्राणां गुह्यरूपधृक् उरुमनोभवः पातु जानुनी नररूपधृक् जङ्घे पातु धराभार हर्ता योषौ नृकेसरी सुरराज्यप्रदः पातु पादौ मे निर्हरीश्वरः सहस्रशीर्षा पुरुषः पातु मे सर्वसस्तनुं महोग्रः पूर्वतः पातु महावीराग्रजोद्गतः महाविष्णुर्दक्षिणे तु महाज्वालस्तु नैऋतौ पश्चिमे पातु सर्वेषु दिशि मे सर्वतोमुखः नरसिंहः पातु वायव्यां सौम्यां भूषणविग्रहः ईशान्यां पातु भद्रौ मे सर्वमङ्गलदायकः
संसारभयदः पातु मृत्यो मृत्युर्नरकेसरी। इन्द्रं नरसिंहकवचं प्रह्लादमुखमण्डितं भक्तिमान्यः पठेन्नित्यं सर्वपापै प्रमुच्यते। पुत्रवान् धनवान् लोके दीर्घायुरुपजायते। यं यं कामयते कामं तं तं प्रत्यो न संशयं। सर्वत्र जयमाप्नोति सर्वत्र विजयी भवेत्। भूम्यन्तरिक्षदिव्यानां ग्रहाणां विनिवारणं वृश्चिकोरगसम्भूत विशापहरणं परं ब्रह्मराक्षसयक्षाणां दूरोत्संसारकारणं। भूर्जेवातालपत्रे वा कवचं लिखितं शुभं करमूले धृतं येन सिद्धेयुः कर्मसिद्धयः। देवासुरमनुष्येषु स्वं स्वमेव जयं लभेत्। एकसन्ध्यं त्रिसन्ध्यं वा यः पठेत् नियतो नरः। सर्वमङ्गलमाङ्गल्यं भुक्तिमुक्ति च विन्दति। 32सहस्राणि पठेच्छुद्धात्मनः नृणां। कवचस्यास्य मन्त्रस्य मन्त्रसिद्धि प्रजायते। अनेन मन्त्रराजेन कृत्वा भस्माभिमन्त्रणं तिलकं विन्यसेध्यस्तु तस्य ग्रहभयं हरेत्। त्रिवारं जपमानस्तु दन्तं वार्यभिमन्त्र च प्रासयेद्यो नरो मन्त्रं नरसिंहध्यायमाचरेत्। तस्य रोगा प्रणश्यन्ति ये च शुकुक्षिसम्भवा। किमन्त्रबहुनोक्तेन नरसिंहसदृशो भवेत्। मनसा चिन्तितं यस्तु स तच्च प्राप्नोत् संशयम्। नरसिंहकवचं वक्ष्ये प्रह्लादेनोदितं पुरा। सर्वरक्षाकरं पुण्यं सर्वोपद्रवनाशनं सर्वसम्पत्करं चैव स्वर्गमोक्षप्रदायकं। ध्यात्वा नरसिंहदेवेशं हेमसिंहासनस्थितं विव्रतास्यं त्रिनयनं शरदिन्दुसमप्रभं लक्ष्म्यालिङ्गितवामाङ्गं विभूतिभिरुपाश्रितं चतुर्भुजं कोमलाङ्गं स्वर्णकुण्डलशोभितं सरोजशोभितोरस्कं रत्नकेयूरमुद्रितं तप्तकाञ्चनसङ्काशं पीतनिर्मलवासनम् इन्द्रादिसुरमौलिस्तस्फुरन्माणिक्यदीप्तिभिः विराजितपदं द्वन्द्वं शङ्खचक्रादिभेतिभिः गरुत्मता सविनयं स्तूयमानं मुदान्वितं स्वहृत्कमलसंवासं कृत्वा तु कवचं पठेत्। नरसिंहो मे शिरः पातु लोकरक्षात्मसम्भवः सर्वगोपीस्तवं वास फालं मे रक्षतु ध्वनिं। नरसिंहो मे दशो पातु सोमसूर्याग्निरोचनं स्मृति मे पातु नरहरि मुनिर्वर्यस्तुतिप्रियः। नाशां मे सिंहनाशस्तु मुखं लक्ष्मीमुखप्रियः सर्वविद्याधिपः पातु नरसिंहो रशनां मम। वक्रं पादविन्दुवदनः सदा प्रह्लादवन्दितः नरसिंहः पातु मे कण्ठं स्कन्दो भूभरणात्कृतः दिव्यास्त्रौ शोभितभुजौ नरसिंहः पातु मे भुजौ करो मे देववरदो नरसिंहः पातु सर्वतः हृदयं योगिसाध्यश्च निवासं पातु मे हरिः मध्यं पातु हिरण्याक्षः वक्षकुक्षिविदारणः नाभिं मे पातु नरहरिः स्वनाभिब्रह्मसंस्तुतः ब्रह्माण्डकोट्यकट्यां
यस्यासौ पातु मे कटिं गुह्यं मे पातु गुह्यानां मन्त्राणां गुह्यरूपधृक् उरुमनोभवः पातु जानुनी नररूपधृक् जङ्घे पातु धराभार हर्ता योषौ नृकेसरी सुरराज्यप्रदः पातु पादौ मे निर्हरीश्वरः सहस्रशीर्षा पुरुषः पातु मे सर्वशस्तनु महोग्रः पूर्वतः पातु महावीराग्रजोद्गतः महाविष्णुर्दक्षिणे तु महाज्वालस्तु नैऋतौ पश्चिमे पातु सर्वेषु दिशि मे सर्वतोमुखः नरसिंहः पातु वायव्यां सौम्यां भूषणविग्रहः ईशान्यां पातु भद्रौ मे सर्वमङ्गलदायकः संसारभयदः पातु मृत्युर्नृकेसरी इन्द्रं नरसिंहकवचं प्रह्लादमुखमण्डितं भक्तिमान्यः पठेन्नित्यं सर्वपापै प्रमुच्यते पुत्रवान् धनवान् लोके दीर्घायुरुपजायते यं यं कामयते कामं तं तं प्रत्यो न संशयं सर्वत्र जयमाप्नोति सर्वत्र विजयी भवेत् भूम्यन्तरिक्षदिव्यानां ग्रहाणां विनिवारणं वृश्चिकोरगशम्भूत विशापहरणं परं ब्रह्मराक्षसयक्षाणां दूरोत्संसारकारणं भूर्जे वा तालपत्रे वा कवचं लिखितं शुभं करमूले धृतं येन सिद्धेयुः कर्मसिद्धयः देवासुरमनुष्येषु स्वं स्वमेव जयं लभेत् एकसन्ध्यं त्रिसन्ध्यं वा यः पठेत् नियतो नरः सर्वमङ्गलमाङ्गल्यं भुक्तिमुक्ति च विन्दति 32 पठेच्छुद्धात्मनः नृणां कवचस्यास्य मन्त्रस्य मन्त्रसिद्धि प्रजायते अनेन मन्त्रराजेन कृत्वा भस्माभिमन्त्रणं तिलकं विन्यसेध्यस्तु तस्य ग्रहभयं हरेत् त्रिवारं जपमानस्तु दन्तं वार्यभिमन्त्र च प्रासयेद्यो नरो मन्त्रं नरसिंहध्यायमाचरेत् तस्य रोगा प्रणश्यन्ति ये च शुकुक्षिसम्भवा किमन्त्रबहुनोक्तेन नरसिंहसदृशो भवेत् मनसा चिन्तितं यस्तु सतच्च प्रात्योत संशयम् नरसिंहकवचं वक्षे प्रह्लादेनोदितं पुरा सर्वरक्षाकरं पुण्यं सर्वोपद्रवनाशनं सर्वसम्पत्करं चैव स्वर्गमोक्षप्रदायकं ध्यात्वा नरसिंहदेवेशं हेमसिंहासनस्थितं विव्रतास्यं त्रिनयनं शरदिन्दुसमप्रभं लक्ष्म्यालिङ्गितवामाङ्गं विभूतिभिरुपाश्रितं चतुर्भुजं कोमलाङ्गं स्वर्णकुण्डलशोभितं सरोजशोभितोरस्कं रत्नकेयूरमुद्रितं तप्तकाञ्चनसङ्काशं पीतनिर्मलवासनम् इन्द्रादिसुरमौलिस्तस्फुरन्माणिक्यदीप्तिभिः विराजित्पदं द्वन्द्वं शङ्खचक्रादिभेतिभिः गरुत्मता सविनयं स्तूयमानं मुदान्वितं स्वहृत्कमलसंवासं कृत्वा तु कवचं पठेत् नरसिंहो मे शिरः पातु लोकरक्षात्मसम्भवः सर्वगोपीस्तवं वास फालं मे रक्षतु ध्वनिं नरसिंहो मे दशो पातु सोमसूर्याग्निरोचनं स्मृति मे पातु नरहरि
मुनिर्वर्यस्तुतिप्रियः नाशाम्ये सिंहनासस्तु मुखं लक्ष्मीमुखप्रियः सर्वविद्याधिपः पातु नरसिंहो रशनां मम वक्रं पादविन्दुवदनः सदा प्रह्लादवन्दितः नरसिंहः पातु मे कण्ठं स्कन्दो भूभरणात्कृतः दिव्यास्त्रौ शोभितभुजौ नरसिंहः पातु मे भुजौ करो मे देववरदो नरसिंहः पातु सर्वतः हृदयं योगिसाध्यश्च निवासं पातु मे हरिः मध्यं पातु हिरण्याक्षः वक्षः कुक्षिविदारणः नाभिं मे पातु नरहरिः स्वनाभि ब्रह्मसंस्तुतः ब्रह्माण्डकोट्यकट्यां यस्यासौ पातु मे कटिं गुह्यं मे पातु गुह्यानां मन्त्राणां गुह्यरूपधृक् उरुमनोभवः पातु जानुनी नररूपधृक् जङ्घे पातु धराभार हर्ता योषौ नृकेसरी सुरराज्यप्रदः पातु पादौ मे निर्हरीश्वरः सहस्रशीर्षा पुरुषः पातु मे सर्वसस्तनु महोग्रः पूर्वतः पातु महावीराग्रजोद्गृतः महाविष्णुर्दक्षिणे तु महाज्वालस्तु नैऋतौ पश्चिमे पातु सर्वेषु दिशि मे सर्वतोमुखः नरसिंहः पातु वायव्यां सौम्यां भूषणविग्रहः ईशान्यां पातु भद्रौ मे सर्वमङ्गलदायकः संसारभयदः पातु मृत्युर्नृकेसरी इन्द्रं नरसिंहकवचं प्रह्लादमुखमण्डितं भक्तिमान्यः पठेन्नित्यं सर्वपापै प्रमुच्यते पुत्रवान् धनवान् लोके दीर्घायुरुपजायते यं यं कामयते कामं तं तं प्रत्यो न संशयं सर्वत्र जयमाप्नोति सर्वत्र विजयी भवेत् भूम्यन्तरिक्षदिव्यानां ग्रहाणां विनिवारणं वृश्चिकोरगसम्भूत विशापहरणं परं ब्रह्मराक्षसयक्षाणां दूरोत्संसारकारणं भूर्जे वा तालपत्रे वा कवचं लिखितं शुभं करमूले धृतं येन सिद्धेयुः कर्मसिद्धयः देवासुरमनुष्येषु स्वं स्वमेव जयं लभेत् एकसन्ध्यं त्रिसन्ध्यं वा यः पठेत् नियतो नरः सर्वमङ्गलमाङ्गल्यं भुक्तिमुक्ति च विन्दति 32 पठेच्छुद्धात्मनः नृणां कवचस्यास्य मन्त्रस्य मन्त्रसिद्धि प्रजायते अनेन मन्त्रराजेन कृत्वा भस्माभिमन्त्रणं तिलकं विन्यसेध्यस्तु तस्य ग्रहभयं हरेत् त्रिवारं जपमानस्तु दन्तं वार्यभिमन्त्र च प्रासयेद्यो नरो मन्त्रं नरसिंहध्यायमाचरेत् तस्य रोगा प्रणश्यन्ति ये च शूकुक्षिसम्भवा किमन्त्रबहुनोक्तेन नरसिंहसदृशो भवेत् मनसा चिन्तितं यस्तु स तच्च प्रात्योत संशयम्